इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। केन्द्रेण कृषि उत्पादकतां संवर्धयितुं प्रधानमन्त्री धनधान्य कृषि योजना समनुमता। केन्द्रीय मन्त्रिमण्डलेन अन्तरिक्षयात्रिणः शुभांशु शुक्लस्य अन्तरिक्षयात्रायाः श्लाघापूर्वकं प्रस्तावः अभ्युपगमितः। सर्वकारेण अस्य मासस्य 21 तिथौ प्रारभमाणात् संसदः प्रावृट्सत्रात् पूर्वं रविवासरे सर्वदलीयम् उपवेशनम् अस्ति आकारितम्। क्षेत्रे विवर्धमानां सुरक्षा चिन्तां निध्याय भारतेन निजनागरिकाः ईरानस्य अनावश्यकीं यात्रां न कर्तुं परामृष्टाः। अपि च बैडमिण्टन् क्रीडास्पर्धायां लक्ष्यसेनेन सह सात्विक साईराज रंकीरेड्डीत्यस्य चिराग शेट्टी इत्यस्य च युगलं टोक्यो नगरे जापान ओपन स्पर्धायाः द्वितीयं चक्रं प्रविष्टम्। अथ वार्ताः विस्तरेण। कृषि उत्पादकता संवर्धनाय प्रधानमन्त्री धनधान्य कृषि योजना केन्द्रीय मन्त्रिमण्डलेन अनुमोदिता। योजनायाः उद्देश्यः सस्यानां विविधीकरणाय, स्थायी कृषि पद्धतेः संवर्धनाय, सस्यानां भण्डारण समेधनाय, जलसेचन सुविधानां परिष्काराय, ऋणस्य उपलब्धतायै च सौविध्यप्रदानम् अस्ति। अद्य नवदिल्ल्यां मन्त्रिमण्डलसभायाः अनन्तरं वार्ताहरान् विज्ञापयन् सूचना प्रसारणमन्त्री अश्विनी वैष्णवः अवदत् यत् योजनायाः अन्तर्गतं देशे 100 मण्डलानां चयनं भविष्यति, यत्र त्रयाणां प्रमुख संकेतानाम् आधारः मुख्यतया भविष्यति, यथा न्यूनोत्पादकता, न्यून सस्य सघनता, न्यून ऋण वितरणं चेति। अश्विनी वैष्णवः अवदत् यत् 11 विभागेषु अन्य राज्य योजनासु 37 विद्यमानानां योजनानां च माध्यमेन योजनाः कार्यान्विताः भविष्यन्ति। श्री वैष्णवः अवदत् यत् एषा योजना देशस्य 70 लक्षाधिकैककोटि कृषकाणां सहायतां करिष्यति। श्रूयतां तावत्। 100 ऐसे जिले जिसमें कृषि पर 3 पैमानों पर वो बाकी सब जिलों से पीछे हो, ऐसे 100 जिलों को चयनित करके उसमें एक फोकस्ड वे में 11 मंत्रालयों के 36 स्कीम्स, इन सब को कन्वर्ज करके एक इंटीग्रेटेड वे में कृषि का विकास करें, ये प्रधानमंत्री धन धान्य कृषि योजना का उद्देश्य है। बहुत ही महत्वाकांक्षी, बहुत महत्वपूर्ण, बहुत ही एक गेम चेंजिंग स्कीम ये होने वाली है। राज्यों का सहयोग लिया जाएगा भरपूर इसमें, जिले के लेवल पे, ब्लॉक के लेवल पे और राज्य के लेवल पे गहन कंटिन्यूअस मॉनिटरिंग की जाएगी। केन्द्रीय मन्त्रिमण्डलेन एकः प्रस्तावः पारितः अस्ति, यत्र हि अन्तरिक्षयात्रिणः शुभांशु शुक्लस्य अन्तरिक्षयात्रायाः श्लाघा विहितास्ति। ग्रुप कैप्टन शुभांशु शुक्लः ह्यः निजान्तरिक्षयात्रां सम्पाद्य ससुरक्षं पृथिवीं प्रतिनिवर्तितः अस्ति, यो हि भारतस्य अनन्त आकाङ्क्षाणां प्रातिनिध्यं कुरुते। केन्द्रीय मन्त्रिमण्डलीयोपवेशनानन्तरम् अद्य नवदिल्ल्यां सञ्चारमाध्यमानि सम्बोधयन् सूचना प्रसारण मन्त्री अश्विनी वैष्णवः प्रावोचत् यत् शुभांशु शुक्लस्य अन्तरिक्ष अभियानेन साकं भारतस्य अन्तरिक्षे स्थासन संस्थापनस्य स्वप्नस्य साकारीकरणस्य उपक्रमे एकः बृहत् पदक्षेपः उत्थापितः अस्ति। अमुना भणितं यत् केन्द्रीय मन्त्रिमण्डलं भारतीयान्तरिक्ष अनुसन्धान संघटनस्य वैज्ञानिकानाम् अभियन्त्री समुदायस्य च श्लाघां कुरुते, येषाम् आश्रान्त प्रयासैः एषा उपलब्धिः सम्भवा जाता। श्री वैष्णवः एतस्मिन् विषयेऽपि प्रकाशं क्षिप्तवान् यत् तेन मांसपेशीनां पुनर्जननस्य, शैवालस्य, सूक्ष्मजीव विकासस्य, सस्य व्यवहार्यतायाः, सूक्ष्मजीव उत्तरजीवितायाः, अन्तरिक्षे संज्ञानात्मक प्रदर्शनस्य, साइनोबैक्टीरिया इत्यस्य जीवाणुः व्यवहारस्य च विषयेषु सूक्ष्मगुरुत्वाकर्षण विषयकाः अग्रणी प्रयोगाः विहिताः। अमुना एतदपि प्रोदितं यद् एतेन अध्ययनेन मानवान्तरिक्ष उड्डयनस्य सूक्ष्मगुरुत्वाकर्षण विज्ञानस्य च सन्दर्भे वैश्विकः बोधः सुदृढी भविष्यति। अथ च भारतस्य भविष्यकालिकानाम् अभियानानां कृतेऽपि महत्वपूर्णा आधारभूमिः सूचना च प्रदास्यति एतद् अध्ययनम्। श्रूयतां तावत् किं ब्रूते मन्त्रिवर्यः।
आज यूनियन कैबिनेट ने स्पेस के बहुत बड़े अचीवमेंट पर एक प्रस्ताव पारित किया है। आईएसएस से ग्रुप कैप्टन शुभांशु शुक्ला की वापसी पर मंत्रिमंडल ने एक बड़ा संकल्प पारित किया है। आज मंत्रिमंडल कई महत्वपूर्ण विषयों के साथ देश की एक महान उपलब्धि से जुड़ी देश की भावना को अभिव्यक्त कर रही है। 15 जुलाई को भारत की अनंत आकांक्षाओं का प्रतिनिधित्व करते हुए ग्रुप कैप्टन शुभांशु शुक्ला अंतरिक्ष यात्रा से सकुशल धरती पर लौटे हैं। ये समूचे देश के लिए गर्व, गौरव और उल्लास का अवसर है। आज मंत्रिमंडल देश के साथ मिलकर ग्रुप कैप्टन शुभांशु शुक्ला के सफलतापूर्वक पृथ्वी पर लौटने का अभिनंदन करता है। मन्त्री महोदयः अवोचत् यत् एतद् सफलाभियानम् अन्तरिक्षान्वेषणे भारतस्य वैश्विकीं प्रतिष्ठां महत्वपूर्णरूपेण समुत्तुङ्गस्थाने प्रतिष्ठापयति। असौ अवदत् यत् एतद् गगनयानं भारतीयान्तरिक्षस्थासनं समेत्य भारतस्य मानवयुक्तस्य अन्तरिक्ष उड्डयनस्य महत्वाकांक्षाणां दिशि एकः महत्वपूर्णः पदक्षेपो वर्तते। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि श्रुतिगम्यो भविष्यति। सोमवासरात् आरभमाणात् संसदः प्रावृट् सत्रात् पूर्वं रविवासरे सर्वदलीयोपवेशनं सर्वकारेण समाहुतम्। सर्वदलीयोपवेशनस्य अवसरे प्रावृट् सत्रावधौ संसदः द्वयोः सदनयोः सुचारुरूपेण सञ्चालने आचरणार्थं सर्वकारः सर्वेभ्यः राजनैतिकदलेभ्यः आग्रहं करिष्यति। ध्येयमस्ति यत् अस्य मासस्य 21 दिनाङ्कात् आगामि मासस्य 21 दिनाङ्कपर्यन्तं प्रावृट् सत्रं चलिष्यति। सत्रस्य कालखण्डे चर्चार्थम् अभ्युपगमनार्थं च नैकेषां महत्वपूर्णविधेयकानां प्रस्तुतेः सम्भावनाः दृश्यन्ते। ईरान देशस्थितेन भारतीय दूतावासेन भारतीय नागरिकाः ईरान देशस्य अनावश्यक यात्रां न कर्तुम् अध्यर्थिताः सन्ति। विगत सप्ताहेषु तत्र क्षेत्रे संवर्धमानं सुरक्षा समस्या समाह्वानं निध्याय एषः यात्रा परामर्शः दूतावासेन प्रसारितः अस्ति। सोशल मीडिया पटले दूतावासेन भारतीय नागरिकेभ्यः ईरान देशस्य अनावश्यक यात्रायाः पूर्वं स्थितेः सम्यक्तया विचाराय अपि जनेभ्यः परामर्शः प्रदत्तः। दूतावासेन नवीनतम क्षेत्रीय घटनाक्रमाणां निरन्तरं निरीक्षणाय भारतीय अधिकारिभिः प्रसारितानां परामर्शपत्रकाणाम् अनुसरणं कर्तुमपि परामर्शः प्रदत्तः अस्ति। चीफ ऑफ डिफेंस स्टाफ इति रक्षा प्रमुखः जनरल अनिल चौहानः प्रोदैरयत् यत् भारतीय सशस्त्र बलैः सद्य एव ऑपरेशन सिन्दूर इति सैन्याभियानस्य अवसरे पाकिस्तानद्वारा प्रहृतानि मानवरहितानि ड्रोन इत्याख्यानि अस्त्राणि सफलतापूर्वकं निष्क्रीकृतानि। जनरल चौहानः अद्य नवदिल्ल्यां मानवरहित वायवीय अस्त्राणां विषये तेषां च स्वदेशीकरणविषये समायोजिताम् एकां कार्यशालां सम्बोधयति स्म। अनेन प्रोदीरितं यत् पाकिस्तानस्य केनचिदपि ड्रोन इत्याख्येन अस्त्रेण मानवरहित वायवीयस्त्रेण भारतीय सैन्यबलस्य नागरिक क्षेत्रस्य च आधारिक संरचनास्थलेषु न कापि क्षतिः हानिर्वा प्रापिता। अमुना एतदपि प्रोक्तं यत् ऑपरेशन सिन्दूर इति सैन्याभियानेन दैशिकीनां मानवरहित वायवीयास्त्र प्रतिघातक प्रणालीनां नियोजनस्य महत्वपूर्णः पक्षश्चापि प्रकाशम् आनीतः। सहैव वैदेशिक रक्षा प्रविधिषु देशस्य निर्भरतां न्यूनीकर्तुमपि बलम् अनेन प्रदत्तम्। जापान ओपन बैडमिंटन क्रीडा स्पर्धायां भारतस्य अभियानस्य आरम्भः उत्कृष्टरूपेण अभवत्, यत्र अद्य टोक्यो नगरे स्वस्वक्रीडासु प्रभावपूर्णरीत्या क्रीडा विजयानन्तरं सात्विक साईराज रंकीरेड्डी इत्यस्य चिराग शेट्टी इत्यस्य च शीर्ष पुरुषयुगलं द्वितीयचक्रं प्रविष्टम्। अथ च एकल क्रीडकः लक्ष्यः सेनः चापि साफल्येन द्वितीयं चक्रं प्रविष्टः इति वार्ताः।